नमः श्रीगुरुभ्यो नमः अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। श्रियः कान्तोऽनन्तो वरगुणगणैकास्पुः श्रियः कान्तोऽनन्तो वरगुणगणैकास्पदवपुः परमखमतो परमखपदो वाङ्मनसयो अभूमिर्भूमिर्यो न च जनदृशामादिपुरुषो मनस्तत्पादाब्जे परिचरणशक्तं भवतु मे प्रणम्य शिरसाचार्यं स्तदादिष्टेन वत्मना ब्रह्मसूत्रपदान् वेदान्तार्थः प्रकाश्यते। प्रथमं जगद्व्यापारवर्जाधिकरणस्य एकवारं यः चिन्तितस्य ईक्षत्यधिकरणस्य एकवारं पारायणं भवति चेत् अग्रे आनन्दमयाधिकरणम् आरभामः। अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। श्रीमद्वेदार्थसङ्ग्रहे प्रथमाध्यायस्य प्रथमपादस्य क्रमप्राप्तं षष्ठम् अधिकरणम् आनन्दमयाधिकरणम्। आनन्दमयोन्तर अन्योन्तर आत्मा आनन्दमयः इत्येवं रूपेण तैत्तिरीयोपनिषदि आनन्दमयशब्देन अभिधीयमानः तत्र श्रुतौ परमपुरुषः परं ब्रह्म नारायण एव, न कथमपि जीवः जीवविशेषो वा इति दृढयितुम् इदमधिकरणम् आरब्धम्। अतः तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः इत्यारभ्य उपदिश्यमानः वेदवाक्यविशेषः तैत्तिरीयोपनिषद्गतः एव अस्य अधिकरणस्य कृते विषयः। आनन्दमयत्वम् आनन्दमयरूपेण उपदिश्यमानः अत्र जीवः उत परमात्मा इति संशयः। जीवेति पूर्वः पक्षः, परं ब्रह्म पुरुषोत्तमो नारायण एव इति सिद्धान्तः। उभयत्रापि युक्तिप्रत्युक्त्यादिकं तु भवत्येव। तस्माद्वा एतस्माद् विज्ञानमयादन्योन्तर आत्मा इत्येवं रूपेण वदति। एषः शारीरः आत्मा इत्येवं रूपेण उच्यते। शारीरः इति चेत् शरीरसम्बन्धी इत्यर्थः। शरीरस्य सम्बन्धस्तु जीवात्मनः कृते एव भवति इति कृत्वा अत्र जीवात्मनः एव प्रतिपादनं भवितुमर्हति। किञ्च आनन्दमयः इति मयट् प्रत्ययः विकारार्थे मयट्, यथा दारुमयी इत्येवं रूपेण दारुमयं पात्रं, दारुमयी सृक् इत्यादि व्यवहारेषु विकारार्थे मयट् प्रत्ययः भवति। अतः एतादृशविकारार्थकमयप्रत्ययः परमात्मनि तु कथमपि अन्वेतुं न प्रभवति। अतः अत्र उपदिश्यमानः जीव एव इति पूर्वपक्षिणाम् आशयः। परन्तु इदं प्रकरणं तु परमात्मप्रकरणं, परमपुरुषस्यैव अत्र प्रतिपादनं भवति। आनन्दं ब्रह्मणो विद्वान् इत्येवं रूपेण उपदिशति।
अप्राप्य मनसा सह इत्यादि वाङ्मनो अगोचरत्वेन रूपेणापि उपपाद्यमानं भवति। अतः प्रतिपाद्यमानं तु परं ब्रह्मैव कथमपि जीवात्मा न भवति इति राद्धान्तः प्रकाश्यते। अत्र आनन्दमयोऽभ्यासात् विकारशब्दान् नेति चेन्न प्राचुर्यात् तद्धेतुव्यपदेशाच्च मान्त्रवर्णिकमेव च गीयते नेतरोऽनुपपत्तेः भेदव्यपदेशाच्च कामाच्च नानुमानापेक्षा अस्मिन्नस्य च तद्योगं शास्ति इति इदमपि पूर्वतन अधिकरणवत् अष्टसूत्रात्मकमेव अधिकरणम्। यथा ईक्षत्यधिकरणम् अष्टसूत्रात्मकमधिकरणं तथा इदमपि आनन्दमयाधिकरणम् अष्टसूत्रात्मकम् अधिकरणम्। पंचमाधिकरणम् ईक्षत्यधिकरणं षष्ठाधिकरणम् इदम् आनन्दमयाधिकरणम्। अस्य अधिकरणार्थस्य वेदान्तदीपे आचार्यैः उपदिष्टरीत्या कृतदिग्दर्शन अनुगुणम् आलोकनीयम्। तदर्थं लघुप्रयासं कुर्मः। तदादौ अस्य अधिकरणस्य पारायणं च कुर्मः। तैत्तिरीयके तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः इति प्रकृत्य तस्माद्वा एतस्माद्विज्ञानमयादन्योन्तरात्मानन्दमयः इत्यत्र जगत्कारणतया अवगतः आनन्दमयः किं प्रत्यगात्मा उत परमात्मा इति संशयः। प्रत्यगात्मेति पूर्वः पक्षः। कुतः तस्यैष एव शारीरात्मा इति आनन्दमयस्य शारीरत्वश्रवणात्। शारीरो हि शरीरसम्बन्धी स च प्रत्यगात्मैव तस्य चेतनत्वेन ईक्षापूर्विका च सृष्टिः उपपद्यते इति। राद्धान्तस्तु सैषानन्दस्य मीमागुंसा भवति इत्यारभ्य यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् इति निरतिशयदशाशिरस्कः अभ्यस्यमान आनन्दः प्रत्यगात्मनो अर्थान्तरभूतस्य परस्यैव ब्रह्मणः इति निश्चीयते। शारीरात्मत्वञ्च परमात्मन एव। तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः इति आकाशादिजगत्कारणतया अवगतः एव अन्नमयस्य शारीरः आत्मा इति प्रतीयते आत्मान्तर अनिर्देशात्। श्रुत्यन्तरेषु पृथिव्यक्षरादीनां शरीरत्वं परमात्मनः आत्मत्वं च श्रूयते। आत्मत्वं शरीरत्वं परमात्मनः आत्मत्वं च श्रूयते। यस्य पृथिवीशरीरम् इत्यारभ्य एष सर्वभूतान्तर आत्मापहरपाप्मा दिव्यो देव एको नारायणः इति अन्नमयस्य आत्मैव प्राणमयादिषु तस्यैष एव शारीरात्मा यः पूर्वस्य इति अनुकृष्य इति प्रत्यगात्मनो विज्ञानमयस्य च स एव शारीरात्मा आनन्दमये तु तस्यैष एव शारीरात्मा यः पूर्वस्य इति निर्देशः आनन्दमयस्य अनन्यात्मत्वप्रदर्शनार्थः। अतः जगत्कारणतया निर्दिष्टः आनन्दमयः परमात्मैव इति। सूत्रार्थस्तु आनन्दमयशब्दनिर्दिष्टः आकाशादिजगत्कारणभूतः प्रत्यगात्म
आत्मनो अर्थान्तरभूतः परमात्मा कुतः अभ्यासात् तस्य आनन्दस्य निरतिशयत्वप्रतीतिबलात् स एको मानुष आनन्दः तेषतम् इत्यभ्यासात् तस्य च प्रत्यगात्मनि असम्भावितस्य तदतिरिक्ते परमात्मन्येव सम्भवात्। विकारशब्दान्नेति चेन्न प्राचुर्यात् आनन्दमयः इति विकारार्थात् मयच्छब्दात् नायम् अविकृतः परमात्मा अस्य च विकारार्थत्वमेव युक्तम्। अन्नमयः इति विकारोपक्रमादिति चेत् न प्रत्यगात्मन्यपि न जायते म्रियते वा इत्यादि विकारप्रतिषेधात् प्राचुर्यार्थ एव अयं मयट् इति निश्चयात्। अस्मिंश्च आनन्दे यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इति वक्ष्यमाणात् प्राचुर्यात् अयम् आनन्दप्रचुरः परमात्मैव न हि अनवधिकातिशयरूपः प्रभूतानन्दः प्रत्यगात्मनि सम्भवति। तद्धेतुव्यपदेशाच्च एषः ह्येवानन्दयातीति जीवात् जीवान् प्रति आनन्दयितृत्वव्यपदेशात् अयं परमात्मैव मान्त्रवर्णिकमेव च गीयते। सत्यं ज्ञानमनन्तं ब्रह्म इति मन्त्रवर्णोदितं ब्रह्मैव तस्माद्वा एतस्मादात्मना आकाशः सम्भूतः आकाशाद्वायुः इत्यारभ्य आनन्दमयः इति निश्चीयते। ततश्च आनन्दमयो ब्रह्म प्रत्यगात्मनः परिशुद्धं स्वरूपं मन्त्रवर्णोदितम् इत्याशङ्क्याः नेतरोनुपपत्तेः। परस्माद्ब्रह्मणः इतरः प्रत्यगात्मा न मन्त्रवर्णोदितः तस्य इति विपश्चित्वानुपपत्तेः। विविधं पश्यच्चित्वं हि पश्यन् चित्वं हि विपश्चित्वं तच्च सो कामयता बहुस्यां प्रजायेया इत्यादि वाक्योदित निरुपाधिक बहुवचन बहुभवन संकल्परूपं सर्वज्ञत्वं तत्तु प्रत्यगात्मनः परिशुद्धस्यापि न सम्भवति। जगद्व्यापारवर्जं प्रकरणारसन्निहितत्वाच्च इति वक्ष्यमाणत्वात् अतः परं ब्रह्मैव मान्त्रवर्णिकम् भेदव्यपदेशाच्च भीषास्माद्वादः पवते इत्यादिना अग्निवायुसूर्यादिजीववर्गस्य आनन्दमयात् प्रशासितुः प्रशासितव्यत्वेन भेदो व्यपदिश्यते। अतश्च आनन्दमयः परमात्मा इति योजनान्तरं तस्माद्वा एतस्माद्विज्ञानमयादन्योन्तरात्मानन्दमयः इति विज्ञानमयाज्जीवादानन्दमयस्य भेदो व्यपदिश्यते। विज्ञानमयो हि जीव एव न बुद्धिमात्रं मयट् श्रुतेः। अतश्च आनन्दमयः परमात्मा कामाच्च नानुमानापेक्षा कामाच्च सो कामयता इत्यारभ्य इदं सर्वमसृजत इति कामादेव जगत्सर्गश्रवणात् अस्य आनन्दमयस्य जगत्सर्गे न अनुमानगम्यप्रकृत्यपेक्षापि प्रतीयते।
प्रत्यगात्मनः यस्य कस्यचिदपि सर्गे प्रकृत्यपेक्षास्ति अतश्च अयं प्रत्यगात्मनो अन्यः परमात्मा अस्मिंश्च तद्योगं शास्ति अस्मिन्नस्य च तद्योगं शास्ति रसो वै सः रसगृह्येवायं लब्ध्वानन्दी भवति इत्यस्मिन् आनन्दमये रसशब्दनिर्दिष्टे अस्य अयं शब्दनिर्दिष्टस्य जीवस्य रसगृह्येवायं लब्ध्वा अयं जीवः अयं शब्दनिर्दिष्टस्य जीवस्य तल्लाभात् परमपुरुषलाभात् आनन्दयोगं शास्ति शास्त्रम् रसगृह्येवायं लब्ध्वानन्दी भवति इति प्रत्यगात्मनः यल्लाभादानन्दयोगः सः तस्मात् नाम स्वस्मात् अन्यः अन्यैव परमात्मा इति आनन्दमयः परं ब्रह्म इति आनन्दमयाधिकरणम्। श्रीमते रामानुजाय नमः। ईषदिव अस्य अधिकरणस्य अर्थं चिन्तयितुं प्रयतामहे। पूर्वोक्तरीत्या अस्य अधिकरणस्य विषयवाक्यं तैत्तिरीयोपनिषद्गतं वाक्यं तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः इत्यारम्भो भवति शिक्षावल्याम्। तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः आकाशाद् वायुः वायोरग्निः इत्यादि रूपेण भवति। ततोऽप्यग्रे अयं प्राणमयः अन्नमयः प्राणमयः मनोमयः विज्ञानमयः आनन्दमयः इत्येवं रूपेण उच्यते। अन्नमयमुक्त्वा अन्नमयादन्यः, प्राणमयमुक्त्वा प्राणमयादपि अन्यः अयं मनोमयः, मनोमयादपि अन्यः अयं विज्ञानमयः इत्युक्त्वा तस्मात् एतस्मात् विज्ञानमयात् अन्योन्तरः अन्यः अन्तरः आत्मा, अन्तरात्मत्वेन रूपेण अन्तः एव विद्यमानः आत्मायम् अन्तर्वर्तते इति चेत् अन्तर्विद्यमानः सन् नियमनं करोति। स च अन्तरः आत्मा एतस्मात् विज्ञानमयात् जीवात् अन्यः, सः अन्यः आत्मा एषः विज्ञानमयादन्यः कीदृशः इति चेत् आनन्दमयः इति वक्ति। आरम्भस्तु तस्मात् एतस्मात् आत्मन आकाशः सम्भूतः इत्युपपादनम्। आत्मनः परस्तात् आकाशस्य उत्पत्तिः, आकाशात् वायोरुत्पत्तिः, वायोः अग्नेः इत्येवं रूपेण क्रमेण सृष्टिः उच्यते। सृष्टेः कारणत्वेन रूपेण आत्मा अभिहितः, आत्मनः आकाशः सम्भूतः इति। सः आत्मा कः? किम् अन्नमयः? न, तस्मादन्यः। तर्हि कः तस्मादन्यः? प्राणमयः। न, प्राणमयादपि अन्यः। मनोमयः, मनोमयादपि अन्यः विज्ञानमयः।
एवमुक्त्वा विज्ञानमयादपि अन्योन्तर आत्मा आनन्दमयः इति वदति। अयमात्मा तस्माद्वा आत्मना आकाशः सम्भूतः इत्यत्र योऽयमात्मा प्रोक्तः जगत्सृष्टेः कारणत्वेन रूपेण सूक्ष्मात् स्थूलसृष्टिः इति कथनवेलायाम् आकाशाख्यात् सूक्ष्मात् भूतात् क्रमेण सृष्टिर्भवति। तद् आकाशाख्यम् अतिसूक्ष्मं वस्तु भूतं तस्य उत्पत्तिः आत्मनः परस्तादभूत्। स च आत्मा न अन्नमयः न विज्ञानमयः न प्राणमयः न मनोमयः न विज्ञानमयः तस्मादपि अन्यः अयम् आनन्दमयः इत्येवं रूपेण उपपादयति। एवञ्च जगत्सृष्टेः कारणरूपेण विद्या उपपाद्यमानः आत्मा आनन्दमयः इत्येवं रूपेण उच्यते। स च आत्मा कः? किं प्रत्यगात्मा उत परमात्मा इति संशयः। यतोहि तत्र केवलम् आत्मशब्दः एव प्रयुक्तः, तत्र किमपि विशेषणं नास्ति। जीवात्मा इत्यपि नास्ति, पर आत्मा इत्येवं रूपेणापि नास्ति। जीवपररूपविशेषणरहित आत्मशब्दस्यैव तत्र प्रयोगात् स च आत्मा आनन्दमयः इत्येवं रूपेण उपपाद्यते। अतः जगत्कारणत्वेन रूपेण उपपाद्यमानः आनन्दमयः आत्मा कः? किं प्रत्यगात्मा उत परमात्मा इति। यतोहि पूर्व अधिकरणेषु उक्तरीत्या एषः अपि जीवः आनन्दमयः एव, परमपुरुषसमानः एव भवति, आनन्दमपि भुङ्क्ते, भोगसमानता वर्तते। तादृशः अयं जीवः तत्समरूपेण विद्यमानः मुक्तात्मा सर्वथा तु तत्समः एव। कारणत्वेन रूपेणापि जीवः आपाततः आलोकयामः चेत् भवत्यपि। वयमेव खलु जीवात्मानः जीवाः प्रपञ्चगतं प्रत्येकमपि वस्तुतत्त्वं सृजामः, सङ्कल्प्य अपि कुर्मः, आयोजयामः, विविधसामग्रीसमुदयादिकम् उपादाय निर्मिमामः। एवञ्च श्रुतौ उपपाद्यमानः अयम् आत्मा, जगत्कारणत्वेन रूपेण उपपाद्यमानः अयमात्मा कः? आनन्दमयः आत्मा। किं प्रत्यगात्मा उत परमात्मा इति संशयः। संशयस्य बीजं किमिति चेत्, यद्यपि जगत्कारणं ब्रह्म इत्येवं रूपेण वक्तुं शक्यते, परन्तु तस्मिन् प्रकरणे शारीरः आत्मा इत्येवं रूपेण उपपादयति। शारीरम् इति चेत् शरीरसम्बन्धी इत्यर्थः। शरीरसम्बन्धी शारीरम् इति चेत् तदानीं शरीरं पाञ्चभौतिकः देहः, तस्य सम्बन्धः इत्येवं रूपेण पश्यामः चेत् जीवात्मा एव भवेत्। परमात्मनः कुतो अस्य पाञ्चभौतिकदेहस्य सम्बन्धः सम्भवत्येव न। अतः पूर्वपक्षिणः इमम् आनन्दमयं प्रत्यगात्मानमेव ब्रुवन्ति। तत्र कारणं किमिति चेत् वक्ति कुतः? तस्यैष एव शारीर आत्मा
यः पूर्वस्य इत्यादि वाक्यम्। अत्र अन्ते यः पूर्वस्य इति नास्ति, तथापि तस्यैष एव शारीरात्मा इति वक्ति। तर्हि आनन्दमयस्य शारीरात्मत्वं तु प्रोक्तं। शारीरत्वश्रवणात् आनन्दमयस्य शारीरत्वं शरीरसम्बन्धित्वं। शारीरो हि शरीरसम्बन्धी शरीरसम्बन्धी इति चेत् प्रत्यगात्मैव, स च प्रत्यगात्मैव। तस्य चेतनत्व प्रत्यगात्मा, सः तु चेतनः, सः तु संकल्पपूर्वकमपि सृजति। स ईक्षत लोकान्नुसृजा इति भवितुमर्हति। अहमपि जगतीतले किमपि कार्यं कर्तुम् उद्युक्तो भवामि चेत् तत्पूर्वं संकल्पमेव करोमि। संकल्पं कृत्वैव सृजामि। प्रत्येकः अपि जगतीतले विद्यमानः प्रत्येकस्य कार्यस्य सृष्टेः प्राक् संकल्प्यैव कार्यं करोति। अहं संकल्पः इति चेत् तन्न वदामि। श्रीभगवदाज्ञया भगवत्कैङ्कर्यरूपं तिथि मास नक्षत्रादिकम् उक्त्वा इति दृष्ट्या न। यथा परमपुरुषः अहं बहु भवेयम् इत्येवं रूपेण संकल्पमकरोत् इत्येवं रूपेण उच्यते, तद्वत् एषः जीवः अपि अहं येनं वस्तुतत्त्वं सृजामि तद्विषयकज्ञानं मयि वर्तते, तत् सृष्टिकारणरूपेण सामग्रीसमुदयः मत्समीपे वर्तते। अतः संकल्पपूर्वकं सामग्रीसमुदयस्य उपकरणसमुदयस्य सहयोगेन स्रष्टुं प्रवृत्तो भवति चेत् सृष्टिर्भवति। संकल्प एव नास्ति चेत् सृष्टिः कथं भवति? अतः संकल्पपूर्विका सृष्टिः नाम ईक्षापूर्विका सृष्टिः प्रत्यगात्मन्यपि सम्भवति चेतनत्वात्। अतः ईक्षापूर्विका सृष्टिः चेतनत्वेन प्रत्यगात्मन्यपि उपपद्यत एव। अतः अत्र उपपाद्यमानः आनन्दमयः प्रत्यगात्मा एव जीवः एव इति किमर्थं न स्यात् इति एकः साधारणः पूर्वपक्षः। राद्धान्तस्तु अत्र प्रतिपाद्यमानः आनन्दमयः परमात्मैव। कुतः? अभ्यासात्। आनन्दमयस्य तस्य अभ्यासात्, नाम अभ्यस्यमान आनन्दः इत्यर्थः। कथमभ्यासः क्रियते? एकम् आनन्दम् उपादाय तदानन्दापेक्षया शतगुणित आनन्दः, तदानन्दापेक्षया पुनः शतगुणित आनन्दः, मनुष्यानन्दः, देवानन्दः, देवानन्दापेक्षयापि शतगुणित आनन्दः, इन्द्रस्य आनन्दः, तदपेक्षयापि प्रजापतेः इत्युक्त्वा अत्यन्तनिरतिशय आनन्दरूपेण उच्यमानः इत्येवं रूपेण भवति। तत्तादृशनिरतिशय आनन्दः, निरवधिक आनन्दः, नाम यस्य आनन्दस्य सीमा एव नास्ति तत्तादृश आनन्दः। सः आनन्दः कदापि क्षीणः अपि न भवति। अत्यधिक आनन्दः, परमानन्दः, परमानन्दसन्दोहः इत्येवं रूपेण उच्यमानः आनन्दः। तत्तादृशः आनन्दमयः आत्मा इति चेत्
जीवः भवितुमेव नार्हति। तत्कृते तु तादृशप्रभूतानन्दः यदा मुक्तो भवति, नित्यो भवति, परमपुरुषलोके परमपुरुषमेव अनुभूयमानो भवति, तदानीं तदपि परमपुरुष अधीनरूपेणैव तत्कृते तादृशः आनन्दः भवति। सर्वतन्त्रस्वतन्त्ररूपेण तत्तादृशनिर्दिशय आनन्दः तु एतस्य जीवस्य कृते सर्वथा भवितुमेव नार्हति। अतः अभ्यस्यमाननिरतिशय आनन्ददीप्तियुक्तः इत्येवं रूपेण प्रभूतानन्दयुक्तः आनन्दघनरूपेण विद्यमानः अन्तः बहिः सर्वत्रापि आनन्दः आनन्दघनरूपेण भवति। पूर्वमपि आनन्दः एव आसीत्, इदानीमपि आनन्दरूपेणैव वर्तते, अग्रेपि एवमेव भवति। कदापि तत्कृते आनन्दः कृत्रिमः इत्येवं रूपेणापि न भवति, अपि तु स्वाभाविकनिरतिशय आनन्ददीप्तियुक्तः इत्येवं रूपेण उच्यमान अभ्यस्यमान आनन्दमयत्वं यद् उच्यते तत् प्रत्यगात्मनः न सम्भवति, अपि तु परमात्मनः एव तत्स्वरूपम्। अतः आनन्दमयः आत्मा इत्यनेन उच्यमानः जीवात्मा न भवति, सर्वथा न भवितुमर्हति। स्पष्टयति। अभ्यस्यमान आनन्दः इति चेत् स च आनन्दः निरतिशय आनन्दः कीदृशः इति चेत् तस्य आनन्दस्य वाचा अभिधानमपि न भवितुमर्हति। वाचा किं मनसापि चिन्तयितुं न शक्यते तत्तादृशप्रभूतानन्दः। यतो वाचो निवर्तन्ते अप्राप्य मनसा सह, वागपि तस्य आनन्दस्य स्वरूपं कियत् कीदृशम् इति उपवर्णयितुं नार्हति। तद्वागपि प्रतिनिवर्तते। अहं तद्वैभवं न हि कदापि उपपादयितुं शक्नोमि इति प्रत्यावृत्तं भवति। वाक् प्रत्यावृत्तं भवति इत्येतावदेव किम्? मनसा सह वाक् प्रतिनिवृत्तं भवति। केवलं वागेव न, वाक् चिन्तयति, अस्तु मया तु वक्तुं न शक्यते, मनः कदाचित् तस्य आनन्दस्य अवधिं, सीमां, स्वरूपं पूर्णरूपेण चिन्तयितुमर्हं भवेत् इति निश्चिनोति चेत् तदपि न, तद्वाक् मनसा सह अप्राप्य प्रतिनिवर्तते। आङ्ग्लभाषायाम् उच्यते खलु रिबौण्ड् भवति इति। तत् प्राप्तुं न शक्नोति, तत्र अवधिम् आलोकयितुम् अशक्यं सत् प्रत्यागच्छति। यथा एकः नाविकः लघुनाविकः समुद्रं तर्तुम् उत्सुकः सन् प्रवृत्तो भवति। यावत् गच्छति चेदपि तत्कृते जलराशिः एव, कदापि कथमपि परसीमा दृष्टा एव न भवति, आलोकनार्हापि न भवति। अन्ततो गत्वा प्रतिनिवृत्तो भवति। मत्कृते सीमोपलब्धिर्नाभूत् इति। एवम् आनन्दः तस्य आनन्दस्य सीमाम् अवगन्तुं, वक्तुम्, उपवर्णयितुं प्रवृत्ता वाक् प्रतिनिवर्तते। तस्य आनन्दस्य महिमाम्, अतिशयम्, अवधिञ्च अवगन्तुं प्रवृत्तं मनः अपि वाचा सहैव प्रतिनिवृत्तं भवति।
अतः वदति वाक् प्रतिनिवर्तते मनसा सह प्रतिनिवर्तते अप्राप्य निवर्तन्ते तत्तादृशः आनन्दः परमपुरुषस्य परं ब्रह्मतत्त्वस्य ब्रह्मणः आनन्दं विद्वान् तादृशः आनन्दः परमपुरुषस्य परं ब्रह्मतत्त्वस्य कृते इति तु उपासकः विजानीयात् इति निरतिशय दशाशिरस्कः सः तद्दशायाः शिरोप्रायम् अग्रे नास्त्येव तादृश अभ्यस्यमानः आनन्दः प्रत्यगात्मनः अर्थान्तरभूतस्य परस्यैव ब्रह्मणः सम्भवति इति निश्चीयते। कथमपि जीवात्मनः कृते एतादृशः आनन्दविशेषः भवितुमेव नार्हति। अतः परमपुरुषस्यैव अयमानन्दः। शारीरात्मत्वं च परमात्मनः एव। तत्र उक्तं खलु शारीरः आत्मा इत्यस्ति। शारीरं नाम शरीरसम्बन्धी, शरीरसम्बन्धः इत्याकारकत्तु जीवात्मनः एव सम्भवति इत्युक्तं। जीवात्मनः एव शारीरात्मत्वं सम्भवति चेत् परमात्मनः कथं वा न सम्भवति। शारीरात्मत्वमपि परमात्मनः एव। सत्यमेव खलु। शरीरस्य सम्बन्धी शारीरं जीवात्मा शारीरः तस्यापि आत्मा अयं परमात्मा। अतः शारीरात्मत्वमपि तस्यैव परमात्मनः, न तु जीवविशेषस्य अन्यस्य कस्यापि। तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः इति खलु आरम्भः। अतः आकाशादि भूतपञ्चकस्य भूतसमुदयस्य सम्पूर्णस्य प्रपञ्चस्य कारणतया अवगतः यः अन्नमयः आत्मा सः शारीरः आत्मा इत्युच्यते। तदनन्तरं शारीरः आत्मा इत्येवं रूपेण उच्यमानः तत्र आत्मान्तरः अन्यः कोऽपि न निर्दिष्टः, स एव। कथम् एतत् कथं निश्चीयते इति कदाचित् मनसि भवेत्। अतः श्रुत्यन्तरे उक्तमपि आकृष्य अत्र दर्शयति। अंतर्यामि ब्राह्मणे यस्य पृथिवी शरीरम् इत्यादिरूपेण उच्यते। सुबालोपनिषदि पुनः यस्य पृथिवी शरीरं यस्य आपश्शरीरं यस्य मृत्युशरीरम् इत्यादिरूपेण उच्यते। पृथिवी शरीरमिति खलु अभूत् यस्य तस्य परं ब्रह्मतत्त्वस्य। एवमत्रापि अन्नमयस्यापि आत्मा कः इति चेत् अन्नमयस्य अस्य पाञ्चभौतिकस्य देहस्य आत्मा। जीवः यथा आत्मा तथा जीवमपि अन्तर्भाव्य अयं परमात्मा एव आत्मा भवति। अन्यस्य कस्यापि तत्र उपपादनं नास्ति। यस्य यस्य इति उक्त्वा सुबालोपनिषद्यपि अन्ते सः कः इति चेत् नारायणः दिव्यः देवः एकः इति उच्यते। तं नारायणमेव परं ब्रह्मतत्त्वमेव आत्मत्वेन रूपेण उपपादनं करोति। अन्नमयस्य आत्मैव प्राणमयादिषु अन्नमयस्य यः आत्मा
स एव प्राणमयस्यापि आत्मा, प्राणमयस्य यः आत्मा स एव मनोमयस्यापि आत्मा, मनोमयस्य यः आत्मा स एव विज्ञानमयस्यापि आत्मा, विज्ञानमयस्य यः आत्मा स एव आनन्दमयस्यापि आत्मा। आनन्दमयाद् अन्योन्तरात्मा इत्येवं रूपेण निरूपणं नास्ति। तत्र एष ह्येवानन्दयाति इत्यादि उपपादनं वर्तते। अतः दर्शयति तस्यैष आत्मा इति आत्मा यः पूर्वस्य इति अनुकृष्य इति प्रत्यगात्मनो विज्ञानमयस्य च स एव शारीर आत्मा। स एव शारीरः आत्मा, यः अन्नमयस्य आसीत् स एव मनोमयस्य, स एव प्राणमयस्य, स एव विज्ञानमयस्य इति पूर्वं प्रस्तुतमेव शारीरः आत्मा, शारीरः आत्मा, शारीरः आत्मा इत्येवं रूपेण उच्यते। सर्वत्रापि आत्मत्वेन रूपेण उपपाद्यमानः इति चेत् सः जीवः न भवेत्। जीवस्यापि आत्मरूपेण विद्यमानः सः परमपुरुषः एव भवेत्। आनन्दमये तु तस्यैष एव शारीर आत्मा यः पूर्वस्य इति निर्देशः। तस्यैष आनन्दमयस्य एष एव आत्मा यः पूर्वस्य, अनन्तरं पुनः अन्योन्तर आत्मा इति नास्ति। आनन्दमयात् अन्योन्तर आत्मा इति नास्ति। प्राणमयात् अन्योन्तर आत्मा इत्यभूत्, मनोमयात् अन्योन्तरात्मा इति वर्तते। आनन्दमयस्य निरूपणानन्तरम् अन्योन्तरात्मा इति नास्ति। तत् किमर्थमिति चेत् यः पूर्वस्य प्राणमयस्य मनोमयस्य विज्ञानमयस्य स एव अस्य आनन्दमयस्यापि आत्मा। आनन्दमयस्य एतस्य अनन्यात्मत्वम् उपपादयितुमेव उक्तं। यतोहि अग्रे अन्यः अन्तरः आत्मा इति नास्ति। न अन्यः आत्मा अनन्यात्मा, अनन्यात्मनः भावः अनन्यात्मत्वम्, अनन्यात्मत्वम् आनन्दमये भवति। अतः आनन्दमयस्य अनन्यात्मत्वनिर्देशनार्थं, निदर्शनार्थं, प्रदर्शनार्थं एवञ्च योऽयम् आनन्दमयः अन्ततो गत्वा उपपादितः स एव आदौ आत्मन आकाशः सम्भूतः इत्यत्र आत्मशब्देनापि निर्दिष्टः। आकाशादीनाञ्च एतेषां कारणत्वेन रूपेण उपपादितः। चिदचिदात्मकस्य अस्य विचित्रप्रपञ्चस्य कारणत्वेन रूपेण उपपाद्यमानः सः। अतः जगत्कारणतया निर्दिष्टः आनन्दमयः परमात्मैव, न जीवात्मा न प्रत्यगात्मा। अत एव सूत्रम् आनन्दमयः अभ्यासात्, आनन्दमयोऽभ्यासात्, आनन्दमयः आनन्दमयशब्देन यः निर्दिष्टः सः आकाशादि पूर्णप्रपञ्चस्य कारणभूतः। प्रत्यगात्मा न, अपि तु प्रत्यगात्मनः अपेक्षया अन्यः अर्थः, अर्थान्तरभूतः परमात्मा। प्रत्यगात्मनो अर्थान्तरभूतः परमात्मा। आनन्दमयः परमात्मा कुतः? निर्देशात्, अभ्यासात्।
तस्य आनन्दस्य अभ्यासात् निरतिशय आनन्दः इत्येवं रूपेण प्रतीतिः ज्ञानं भवेत्। अतः वारं वारम् अभ्यस्य तत्र तदीय आनन्दस्य निरतिशयत्वं प्रकाश्यते। कथमभ्यस्य स्पष्टयति। अहमेकः मनुष्यः, मत्कृते आनन्दः कदा भवति? भौतिकम् ऐश्वर्यम् अनवधिकातिशयं भवति चेत् मत्कृते आनन्दो भवति। सम्पूर्णं जगत् वित्तमयं भूत्वा तस्य अधिपः भवान् इत्येवं रूपेण माम् उपस्थापयति चेत् तदानीं मत्कृते महान् आनन्दः। कदाचित् टीवी इत्यादिषु दर्शयन्ति खलु, धनधान्यादिकं निखिलमपि प्रभूतं धनं स्वर्णादिकं नाणकादिकं निखिलमपि पूर्णरूपेण इतस्ततः अधस्तात् पुरस्तात् परितः उपरिष्टात् सर्वत्रापि प्रभूतं धनं पूर्णरूपेण कृत्वा तस्य अधिपः भवान् इति उच्यते चेत् तद्धनम् अस्ति, परन्तु अनुभोक्तुमपि सामर्थ्यं भवेत् खलु। तदनुभोक्तुं यावदावश्यकं तावदायुः, तावत् शारीरं बलं, तावत् भोगादीनां भोक्तुं पूर्णरूपेण सामर्थ्यं युवात्वं सर्वमनुगृह्णाति। तदानीं तदैश्वर्यस्य आनन्दः यो वर्तते स च आनन्दः मनुष्यस्य एकः आनन्दः। एवं शतगुणित आनन्दः भवति चेत् देवानां कृते आनन्दः, तदपेक्षयापि शतगुणित आनन्दो भवति चेत् एवं रूपेण गन्धर्वानन्दः, एवं अग्रे अग्रे गत्वा अन्ततो गत्वा प्रजापतिपर्यन्तमपि गच्छन्ति, तादृश आनन्दः। अतः पश्यन्तु, तत्र अभ्यासात् आनन्दमयस्य निरतिशयत्वप्रतीतिः, तस्य अतिशयस्य इयत्ता एव न भवति। तादृश आनन्दः, सः एकः मानुष आनन्दः, ते ये शतं मानुष आनन्दाः, तदपेक्षया शतगुणितानन्दः, एवं रूपेण इत्यादिना आनन्दम् अभ्यासं कृत्वा वारं वारं तस्य अनुसन्धानं कृत्वा इत्याद्यभ्यासात् तस्य प्रत्यगात्मनि असम्भावितस्य परमात्मन्येव सम्भवात्। तादृशः आनन्दः प्रत्यगात्मनि न सम्भवति। ज्ञातमेव, मनुष्येपि न भवति, देवेपि न भवति, प्रजापतावपि न भवति। तदपेक्षयापि निरतिशय आनन्दः, स च आनन्दः एतस्मात् प्रत्यगात्मापेक्षया अतिरिक्ते परमात्मन्येव सम्भवात् आनन्दमयः परमात्मा। कुतः? अभ्यासात्। अभ्यस्य तस्य निरतिशयत्वप्रतिपादनादित्यर्थः। परमात्मन्येव सम्भवात् इति न आनन्दमयः इत्यस्ति खलु। मयट् प्रत्ययः अस्ति, मयट् प्रत्ययः तु विकारार्थे मयट्। दारुमयी सृक् इति भवति, यज्ञशालायां सृक् स्रुवः भवति। सृक् तत्र आहुतिप्रदानार्थं विद्यमानः कश्चन चमसविशेषः, सः दारुमयी, दारुविकारः इत्यर्थः। दारु नाम काष्ठः, काष्ठविकारः। पर्णमयी सृक् इत्येवं रूपेणापि उच्यते, पर्णविकारः इति।
पत्रविकारः इत्यर्थः। अविकारार्थकमयट् प्रत्ययः एव। एवञ्च आनन्दमयः आनन्दविकारः इत्यभूत्। विकारः तु परमात्मनि न सम्भवति। विकारस्य परमात्मनि असम्भवात् अयं प्रत्यगात्मा एव स्यात्। कथमपि प्रत्यगात्मनि तु विकारः वक्तुं शक्यते स्वभावे विकारो भवति इति। परमात्मनि तु स्वभावेपि विकारो नास्ति, स्वरूपेपि विकारो नास्ति। अतः मयट् प्रत्यययोगः एव न सम्भवति। अस्य च विकारार्थत्वमेव युक्तम्। विकारार्थमेव इति किमर्थं स्वीक्रियते इति चेत् अन्नमयशब्दः अस्ति। अन्नमयः इति चेत् अन्नविकारः एव। अन्नविकारः शारीरः आत्मा इति चेत् एषः जीवः एव। तत्र विकारोपक्रमात् अन्नमये विकारः भवति, मनोमये विकारः भवति। एवं विकारार्थत्वमेव अत्रापि मयट् प्रत्ययः। अतः विकारशब्दात् विकारार्थकमयट् प्रत्ययात् आनन्दमयः प्रत्यगात्मा एव न परमात्मा इति चेत् न। प्रत्यगात्मन्यपि विकारः न सम्भवति। यतोहि प्रत्यगात्मा स्वतः तु शुद्धः, स्वतः तु ज्ञानस्वरूपेण एषः सर्वत्रापि व्याप्य विद्यमानः एव। ज्ञानेन स्वीयेन सर्वत्र व्याप्य वर्तते। अतः एव उच्यते अपि न जायते म्रियते वा विपश्चित् नायं कुतश्चिन्न बभूव कश्चित्। तत्र विकारः प्रतिषिध्यते। न जायते न म्रियते, जीवः नित्यः। अतः विकारः जीवात्मनि अपि न सम्भवति। एवञ्च मयट् प्रत्ययः अन्नमयः प्राणमयः मनोमयः इत्यादिषु प्रयुज्यमानः मयट् प्रत्ययः विकारार्थकमयट् प्रत्ययः नास्ति। तर्हि प्राचुर्यार्थे अपि मयट् प्रत्ययः अस्ति। मयट् प्रत्ययः यथा विकारार्थे भवति तथा प्राचुर्यार्थे, प्राचुर्यं नाम अधिकम् इत्यर्थः। धनी, धान्यमयी, धान्यमयं शरीरम् इति कदापि न भवति। धान्याधिकः इत्यर्थः। धान्यमयोऽयं वणिक्। वणिक् धान्यमयो वर्तते। यत् अत्यधिकधान्यविशिष्टः अयं वणिक् इत्यर्थः। व्यापारार्थम् अधिकादधिकधान्यादिकं प्रभूतरूपेण संगृह्य स्थापयति। तदानीम् आधिक्यार्थे एव मयट् प्रत्ययः। अतः यथा मयट् प्रत्ययः विकारार्थे भवति तथा आधिक्यार्थेपि भवति, प्रभूतार्थेपि भवति। अत्र प्रयुज्यमानः मयट् प्रत्ययः विकारार्थे नास्ति। यद्यपि अन्नमयः इत्यत्र विकारार्थे इव दृश्यते, न अन्नमयः इति चेत् भूतमयः इत्यर्थः। प्राणमयः इति चेत् प्राणाधिकः इत्यर्थः। मनोमयः इति चेत् मनोरूप इन्द्रियाधिकरूपेणैव, नाम तत्स्तरे एव विद्यमानः। एवञ्च अन्ततो गत्वा जीवमयः, विज्ञानमयः इत्यर्थः। ज्ञानमयः इति ज्ञानस्वरूपेण ज्ञानप्राचुर्यम् इत्यर्थः। अन्नप्राचुर्यं, मनःप्राचुर्यं,
विज्ञानप्राचुर्यं तदेव उच्यते तत्रापि। एवञ्च आनन्दप्राचुर्यम्, आनन्दप्राचुर्यात् अन्यत् किमपि नास्ति। तत्तादृशम् आनन्दप्राचुर्यम् इति चेत् तत्सर्वं तस्यैव परमात्मनः एव। अन्नप्रचुररूपेण, मनःप्रचुररूपेण, प्राणप्रचुररूपेण, अन्ततो गत्वा आनन्दप्रचुररूपेणापि विद्यमानः एषः परमात्मा एव, न प्रत्यगात्मा इति उपपादयितुमेव इदम् आरब्धम्। प्राचुर्यम् इति कथं ज्ञायते इति चेत् अन्ततो गत्वा वदति यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इति। विकारप्रतिषेधात् प्राचुर्यार्थे एव अयं मयट् इति निश्चयात्। अस्मिंश्च आनन्दे प्राचुर्यं कथं ज्ञायते? यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इति वक्ष्यमाणात् प्राचुर्यात् अयम् आनन्दप्रचुरः, आनन्दाधिकः, आनन्दशिरस्कः परमात्मैव। आनन्दशिरस्कः, आनन्द अधिकः, आनन्दप्रचुरः इति चेत् किं? प्रभूतानन्दः इत्यर्थः। प्रभूतम् इति चेत् अत्यधिकम् इत्यर्थः। तस्य आनन्दस्य अतिशयस्यापि अवधिः न ज्ञायते, नावगन्तुं शक्यते। अवधिरेव नास्ति, अनवधिक अतिशयरूपः अयम् आनन्दः। आनन्दस्य योऽयम् अतिशयो वर्तते तस्य अवधिरेव नास्ति, न अवधिः, अनवधिकातिशयरूपः अयम् आनन्दः, प्रभूतानन्दः। स च आनन्दः कहते न हि प्रत्यगात्मनि सम्भवति। कथमपि परमपुरुषे एव सम्भवति, जीवात्मनि नैव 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 च। किञ्च योऽयम् आनन्दस्वरूपः, प्रभूतानन्दस्वरूपः, अनवधिकातिशयानन्दस्वरूपः वर्तते, सः येनं जीवात्मानम् आनन्दयाति इत्येवं रूपेण प्रयोगः अस्ति। एषः प्रभूतानन्दः आत्मा एव हि प्रसिद्धौ, एष एव हि आनन्दयाति। आनन्दयाति इति तत्र लेट् प्रयोगः, आनन्दयति इत्यर्थः। आनन्दयति इत्यर्थे आनन्दयाति इत्येवं रूपेण प्रयोगः। वेदे लेड् वेदे इति खलु भवति। लड्वर्तमाने लेड् वेदे, वेदे लेट् लकारः। अतः आनन्दयति इत्यस्मिन् अर्थे आनन्दयाति इत्येवं रूपेण प्रयोगः। एषः परमपुरुषः एव येनं जीवात्मानम् आनन्दयति। आनन्दयति इति मया वक्तव्यं नास्ति, तत् प्रसिद्धम्। प्रसिद्धमिति चेत् अहमपि अवगच्छामि, भवानपि अवगच्छति। आपको भी मालूम है, मुझे भी मालूम है, वो ही हमें आनंद दे रहा है। ऐसा स एव आनन्दयति इति जीवान् प्रति आनन्दयितृत्वं, जीवान् प्रति आनन्दयितृत्वं परमात्मनि उच्यते। जीवान् प्रति आनन्दयितृत्वम् उच्यते कस्मिन्? जीवे एव नोच्यते, जीवात् भिन्ने एव उच्यते। जीवात् भिन्ने कस्मिन्? निरतिशय आनन्दयुक्ते, अनवधिकातिशय आनन्दयुक्ते परमात्मनि एव उच्यते। अतः आनन्दयितृत्वव्यपदेशादपि हेतोः तद्धेतुव्यपदेशात्, तस्य हेतुत्वेन रूपेण व्यपदेशात्, तस्य जीवात्मनः आनन्दस्य कृते हेतुत्वेन कारणत्वेन रूपेण व्यपदेशात्, प्रतिपादनात्, विशेषेण प्रतिपादनात् अयं परमात्मा एव तद्धेतुव्यपदेशाच्च।
तस्य आनन्दस्य जीवात्मनः आनन्दस्य कृते हेतुत्वेन रूपेणापि स्पष्टरूपेण श्रुतौ एष ह्येव आनन्दयाति इति घण्टाघोषम् उपपादनादित्यर्थः। न केवलं तावदेव मान्त्रवर्णिकमेव च गीयते। मंत्रवर्णः उपनिषन्मन्त्रः, मंत्रवर्णस्य इदं मान्त्रवर्णं, मंत्रवर्णैः उक्तं मान्त्रवर्णं, मान्त्रवर्णमेव मान्त्रवर्णिकं। मंत्रवर्णैः उक्तं किम् इति चेत् परं ब्रह्मैव, न तु जीवः। मंत्रवर्णैः उक्तं मंत्रवर्णोदितम् इदं परं ब्रह्मैव। अतः परमात्मनः एव अभिधानात्। कुत्र? अत्रैव तैत्तिरीय उपनिषदि एव। सत्यं ज्ञानमनन्तं ब्रह्म इत्युच्यते। सत्यत्व ज्ञानत्व अनन्तत्वादि विशिष्टम् इदं परं ब्रह्म इत्येवं रूपेण उच्यते। एतस्मिन्नेव प्रकरणे मंत्रवर्णैः उदितम् उक्तं ब्रह्मैव। अतः तस्माद्वा एतस्माद् आत्मना आकाशः सम्भूतः इत्यत्र आत्मशब्देनापि उच्यमानः स एव परमपुरुषः एव भवेत्। ब्रह्मशब्देन यदुदितं तदेव खलु भवेत्। सत्यं ज्ञानमनन्तं ब्रह्म इत्यत्र ब्रह्मशब्देन यदुदितं तदेव अत्र आत्मशब्देन उच्यमानं भवेत्। आत्मनः आकाशः इति चेत् ब्रह्मतत्त्वात् आकाशः इत्यर्थः। तस्यैव अनुवर्तनम् कृत्वा अग्रे आनंद प्रचुर आनन्दयुक्तम् इत्येवं रूपेण उच्यमानम् आनन्दमयः इति तु तदेव ब्रह्म खलु भवेत्। आरम्भः एकस्य, मध्ये अन्यस्य, अन्ततो अपरस्य इत्येवं रूपेण एकस्मिन्नेव प्रकरणे एकस्यैव प्रतिपादनम् आरब्धं तर्हि तस्यैव खलु उपसंहारः भवति, न तु अन्यस्य कस्यापि। अतः वदति स्पष्टरूपेण तस्माद्वा एतस्माद् आत्मनः आकाशः इत्यारभ्यापि आनन्दमयः इत्येवं रूपेण मन्त्रवर्णोदितं ब्रह्मैव गीयते। तदेव गानविषयरूपं भवति, उपपादनविषयं भवति, प्रतिपादनविषयं भवति। अतः अपि हेतोः मंत्रवर्णैः उदितत्वादपि हेतोः इदमानन्दमयं ब्रह्मैव न जीवतत्वं। ततश्च आनन्दमयः ब्रह्म। प्रत्यगात्मनः परिशुद्धं स्वरूपं मंत्रवर्णोदितं न सत्यं ज्ञानमनन्तं ब्रह्म इत्यत्रापि सत्यत्वज्ञानत्व अनन्तत्वादि विशिष्टम् इदं शुद्धात्मस्वरूपं प्रत्यगात्मा जीवात्मा मुक्तात्मा तदेव खलु भवेदित्यपि कदाचित् आशङ्क्य उपपादनं कर्तुम् आरभते चेत् प्रत्यगात्मनः परिशुद्धं स्वरूपमेव अत्र मन्त्रवर्णोदितम्। अतः तस्यैव एतस्माद् आत्मनः आकाशः इत्यारब्धम्। अतः आनन्दमयं परं ब्रह्म इत्येवं रूपेणापि उच्यमानं जीवात्मतत्त्वमेव प्रत्यगात्मतत्त्वमेव इति किमर्थं न स्यात् इति पुनराशङ्क्यते चेत् तद्वक्ति नेतरोऽनुपपत्तेः एतस्मात् परब्रह्मतत्त्वात् इतरः न। कुतः अनुपपत्तेः? कथमनुपपत्तिः दर्शयति? परस्माद् ब्रह्मणः इतरः प्रत्यगात्मा न मंत्रवर्णोदितः। सत्यं ज्ञानमनन्तं ब्रह्म इत्याकारक मंत्रवर्णैः उदितं ब्रह्मशब्देन उदितं तत्
परं ब्रह्मैव प्रत्यगात्मा न। कुतः? तस्य हि विपश्चित्वानुपपत्तेः। तस्य विपश्चित्वमेव न संभवति। विपश्चिता विविधं पश्यति इति विपश्चित्। विविधदर्शनं तत् सीमितपरिमितस्य कृते कथं सम्भवति? कदाचित् इदानीं परिमितं न स्यात्। मुक्तावस्थायां पूर्वं तु परिमितमेव आसीत्। मुक्तावस्थायामपि भगवदायत्तमेव एतदीयम् अपरिमितत्वं। विविधदर्शनमपि स्वतन्त्ररूपेण विद्यमानं न भवत्येव कदापि। अतः विपश्चित् शब्दवाच्यम् इत्येवं रूपेण भवति चेत् तत् विविधं पश्यच्चित्वं, विविधं पश्यन् चित्वं ज्ञानस्वरूपं। विविधं पश्यच्चित्वं हि विपश्चित्वं। तच्च विपश्चित्वं कस्य? परमपुरुषस्य कृते एव। अत एव सः अहं बहु भवेयम् इति सङ्कल्पं कर्तुं शक्नोति। सो कामयता सः विपश्चित् अकामयता। किमिति? बहुस्यां प्रजायेय इति। विपश्चित्वं नास्ति चेत् बहुप्रजा विविधसृष्टिः एव सम्भवति। सामान्यरूपेण एकस्यां वाणिज्यसंस्थायां बिज़नेस् संस्थाने किमपि स्रष्टुम् MD आरम्भं करोति चेत् तत्कृते एव विविधज्ञानमपेक्षितं। यदि न भवति तर्हि सः तादृश संस्थायाः सृष्टिकर्ता एव भवितुं नार्हति। सर्जनमेव सामान्यस्य एकस्य वस्तुनः सर्जनमपि कर्तुं न शक्नोति। एवञ्च परिपूर्णस्य प्रपञ्चस्य सृष्टिः, तदर्थं सर्वं विज्ञाय स्वयं बहु भवति इत्येवं रूपेण सङ्कल्पं कृत्वा प्रवृत्तो भवति। तत्तादृशं विपश्चित्वं न हि जीवात्मनि जीवात्मविशेषे वा अन्यस्मिन् कस्मिंश्चिदपि देवे देवतान्तरे कस्मिंश्चिदपि न कथमपि न सम्भवति। इत्यादि वाक्योदितनिरुपाधिकबहुभवनसङ्कल्पः, उपाधिरहितबहुभवनसङ्कल्पः। अस्माकं तु कदाचित् बहुभवनसङ्कल्पादिकं भवति चेदपि वयं बहु भूत्वा कार्यं कुर्मः चेदपि सोपाधिकबहुभवनमेव। कमपि यन्त्रम् एकं हस्ते उपादाय तद्वारा एव बहु भवामः, अथवा अत्रापि भवामः अन्यत्रापि भवामः। इदानीं भवान् तत्रापि अस्ति अत्रापि अस्ति, अहम् अत्रापि अस्मि, मेल्कोटे मध्येपि अस्मि, परन्तु एकं यन्त्रं माध्यमरूपेण उपादाय। भवानपि अत्र वर्तते, परन्तु एकं यन्त्रं माध्यमरूपेण उपादाय केवलं वाङ्मूला एव अवस्थितिः भवतामपि ममापि। भौतिकरूपेण अवस्थितिस्तु न सर्वथा सम्भवति। तदपि वाङ्मूला अवस्थितिरपि सोपाधिका अवस्थितिरेव। परमपुरुषस्य एवं नास्ति, निरुपाधिक अवस्थानं सर्वत्रापि। अत एव सः आत्मा आपलव्याप्तौ विभुरूपेण सर्वत्रापि व्याप्य विद्यमानः। सः एव एवं रूपेण सङ्कल्पं कृत्वा बहुभवनसङ्कल्पं कर्तुमर्हति। तत्तादृशं बहुभवनसङ्कल्परूपं सर्वज्ञत्वं न हि मयि वा भवत्सु वा अन्यस्मिन् वा देवतान्तरे वा देवाधिदेवे वा अन्यस्मिन् वा कस्मिंश्चिदपि सम्भवति। इन्द्रादिष्वपि न सम्भवति, ब्रह्मादिष्वपि न सम्भवति। तत्तादृशं सर्वज्ञत्वं तत्तु तस्मिन्नेव। तत्तु प्रत्यगात्मनः कस्य परिशुद्धस्यापि न सम्भवति तादृशं सर्वज्ञत्वं।
कथमुच्यते चेत् श्रुतिरेव वक्ति श्रुत्यनुगुणरूपेण बादरायणैः व्यासमहर्षिभिः अपि उक्तं जगद्व्यापारवर्ज्यम् इति। शुद्धात्मा एषः प्रत्यगात्मा परमपुरुषसमानः अपि भवति, तद्वदेव भोगान् भुङ्क्ते। एषः अपि जरारहितः भवति, मृत्युरहितः भवति। विजरो विमृत्युर्विशोको विजिघत्सो अपिपासो सत्यकामः सत्यसङ्कल्पः। सत्यसङ्कल्पत्वमपि आयाति, परन्तु तत्तादृशं सर्वज्ञत्वं जगद्व्यापार अर्हसर्वज्ञत्वं नैव च। अतः जगद्व्यापारवर्जं प्रकरणात् असन्निहितत्वाच्च इति स्पष्टरूपेण वक्ष्यमाणत्वात्। कुत्र? चतुर्थाध्याये। अतः मान्त्रवर्णिकम् इदं सत्यं ज्ञानमनन्तं ब्रह्म इत्यनेन उच्यमानं ब्रह्मशब्दवाच्यं प्रत्यगात्मा नैव परं ब्रह्मैव परमात्मैव। अतः नेतरः एतस्मात् अन्यत् मान्त्रवर्णिकोदितं न भवति, मान्त्रवर्णिकं न भवति। एतदेव भवति, परं ब्रह्मैव भवति। न केवलं तावदेव, एतत् मन्त्रवर्णोदितं यत् परं ब्रह्म वर्तते तदधीनमेव निखिलं चलति इत्येवं रूपेण उपपाद्यमानं वर्तते। तर्हि तदेव एतत् कथं स्यात्? यत् सृष्टं भवति भूतादिकम् आकाशः वायुः जलं तेजः पृथिवी, आकाशाद् वायुः वायोराद आत्मनः आकाशः इति खलु उच्यते। एतत् सर्वं सृज्यम् इदं तन्मध्ये वायुः अपि एकः। वायुः तस्य भीत्या पवते, तेजः तस्य भीत्या ज्वलते, सूर्यः तस्य भीत्या उदितो भवति, चन्द्रमाः तस्य भीत्या उदितो भवति। सूर्या चन्द्रमसौ विधृतौ तिष्ठतः भीषास्माद्वातः पवते भीषोदेति सूर्यः, भीषास्मादग्निश्च इन्द्रश्च, इन्द्रोऽपि देवाधिदेवः देवतान्तराणां च सर्वेषां नियमनादिकं परमपुरुषस्य तस्य नियमनादेव करोति, तद्भीत्या एव करोति। अग्निवायुसूर्यादिजीववर्गस्य आनन्दमयात् प्रशासितुः अन्यत्वेन रूपेणैव उपपादनं वर्तते। प्रशासितव्यम् इदं निखिलमपि, प्रशासिता सः तस्य भीत्या पवते। तच्छब्दवाच्यं तु तत् प्रशासितृ, तस्मात् इदं भिन्नं निखिलम् अग्निवायुवादिकं प्रशासितव्यत्वेन रूपेण कीर्त्यमानं, प्रशासयितुं योग्यं, प्रशासनकर्तृ प्रशासिता। प्रशासितुः ब्रह्मतत्त्वस्य परमपुरुषस्य परं ब्रह्मतत्त्वस्य परमात्मनः अपेक्षया भिन्नरूपेण परमात्मनः भेदः एव अत्र एतेषु प्रशासितव्येषु इन्द्र अग्निवायुवादिषु आकाशादिषु उत्पद्यमानेषु सर्वेष्वपि व्यपदिश्यते, उपपाद्यते। अतः प्रशासितव्यत्वेन भेदो व्यपदिश्यते। भेदस्य व्यपदेशादपि हेतोः आनन्दमयः परमात्मा न तु जीवः। अत्रैव योजनान्तरं भेदव्यपदेशाच्च इत्यस्यैव तत्रैव तस्माद्वा एतस्माद् विज्ञानमयादन्योऽन्तर आत्मा आनन्दमयः, विज्ञानमयादन्यः आत्मा आनन्दमयः इत्युच्यते।
विज्ञानमयः इति आत्मा आनन्दमयः इति विज्ञानमयात् जीवात् अन्यः अयं कः आनन्दमयः आनन्दमये विज्ञानमयात् जीवात् भेदः एव उच्यते विज्ञानमयः विज्ञानप्रचुरः ज्ञानप्रचुरः ज्ञानस्वरूपः ज्ञानगुणकः ज्ञानाधिकः जीवः जीवापेक्षयापि अयं भिन्नः यद्यपि ज्ञानगुणकः ज्ञानस्वरूपः सोऽपि परमात्मा परन्तु प्रभूतज्ञानः सर्वज्ञत्वादि समस्त आनन्दमयरूपेण विद्यमानः परमपुरुषः अयम् एषः आनन्दमयः एव तस्य जीवस्यापि आनन्दम् उत्पादयति विज्ञानमयः इत्यनेन बुद्धिः नोच्यते विज्ञानमयः इत्यनेन विज्ञानप्रचुरः जीवः उच्यते न बुद्धिमात्रं मयट् श्रुतेः अन्यथा विज्ञानम् इत्येव उच्येत विज्ञानमयः इति नोच्येत अतः विज्ञानप्रचुरः जीवः विज्ञानप्रचुरात् एतस्मात् जीवात् अपि अन्यः अयम् आनन्दप्रचुरः आनन्दमयः आत्मा सः भिन्नः एव विज्ञानमयात् अन्योन्तर आत्मा एतस्मात् आनन्दमयात् अन्योन्तर आत्मा इत्येवं रूपेण तु अग्रे नास्ति उपपादनमेव नास्ति अतः कामाच्च अतश्च आनन्दमयः परमात्मैव श्रूयते वा कामाच्च नानुमानापेक्षा तत्रैव षष्ठे प्रपाठके सृष्टिकारणत्वेन रूपेण उपपवाद्यमान अवसरे सः आनन्दमयः अकामयता इत्येवं रूपेण उच्यते सोकामयता बहुस्यां प्रजायेयेति इति अहमेव बहुभवेयम् इत्येवं रूपेण चिन्तयति खलु कामात् अहं बहुभवामि इति इच्छां प्रकाशयति भो सोकामयता इदगुं सर्वमसृजता सः अहं बहुभवामि इत्येवं रूपेण बहुस्यां प्रजायेयति इति अन्यत्र परन्तु सोकामयता इति तु अस्ति अत्र सः इच्छाम् अकुरुत इच्छां कृत्वा इदगुं सर्वमसृजत इदमः प्रत्यक्षगतं प्रत्यक्षतः यत् अस्माकं पुरतः एव दृश्यमानम् अनुभूयमानं श्राव्यमानं ग्राह्यमानं गृह्यमानं रस्यमानं स्पृश्यमानं च सर्वं वर्तते खलु प्रत्यक्षरूपेण तस्य सर्वस्यापि सर्जनमकरोत् असृजत इति सः आनन्दमयः परं ब्रह्म कामादेव जगत् सृजति जगत्सर्गश्रवणात् अस्य आनन्दमयस्य जगत्सर्गेः आनन्दमयस्यैव जगत्सर्गे कारणत्वम् अतः अनुमानगम्य प्रकृत्या इदं सर्वं सृष्टं भवति इति न प्रकृतिः कर्त्री इत्येवं रूपेण ये परं कापिलाः उपपादयन्ति तत् सर्वथा अत्रैव तिरस्कृतं भवति प्रकृतिः तु सः अकामयता इच्छामकुरुता सङ्कल्पमकुरुता इति वक्तुं न प्रभवति अचेतनत्वात् अचेतनस्य कर्तृत्वं ते परं ब्रुवन्ति
तन्न संगच्छते अतः आनुमानिकस्य अनुमानगम्यस्य प्रकृतेः यद् प्रकृत्यपेक्षापि न प्रतीयते प्रकृत्यपेक्षापि नास्ति सः अकामयत इदगुं सर्वमसृजत इदं सर्वमसृजत कथम् इति चेत् बहुस्यां प्रजायेयेति इत्यत्र विद्यमानम् अपरं वाक्यं तदनुगुणत्वेन रूपेण चिन्तयामः चेत् स्वयमेव बहु अभवत् स्वयमेव निमित्तं स्वयमेव उपादानम् अतः परं ब्रह्म तत्त्वस्य कृते अभिन्ननिमित्तोपादानत्वं यच्च सर्वतन्त्रप्रतितन्त्रसिद्धान्तरूपेण विद्यमानम् निमित्तत्वं केचन ब्रुवन्ति परमपुरुषस्य परं ब्रह्मतत्त्वस्य ईश्वरस्य कृते उपादानत्वम् अन्ये केचन ब्रुवन्ति तत्कृते प्रकृतेरेव कारणत्वम् अन्ये केचन ब्रुवन्ति प्रकृतेरेव कर्तृत्वमपि अन्ये केचन ब्रुवन्ति परन्तु निमित्तत्वम् उपादानत्वं निखिलमपि परमपुरुषस्यैव इत्येवं रूपेण उच्यमानम् इदम् अप्रतिमसिद्धान्तं भगवद्रामानुजार्यैः प्रवर्तितं पूर्वाचार्यैः सर्वैः अपि दिग्दर्शनरूपेण अनुगृहीतम् अतः न अनुमानगम्य प्रकृत्यपेक्षया अपेक्षापि अत्र प्रतीयते अतः वदति अनुमानापेक्षापि नास्ति कामात् इच्छया करोति इति वदति इच्छा तु अनुमानस्य तस्य प्रकृतेः न सम्भवत्येव कामाच्च न अनुमानापेक्षा अनुमानम् अनुमानगम्यं प्रकृतिः अनुमानगम्या प्रकृतिः जडम् अचेतनं तस्यापि अपेक्षा न प्रतीयते अपेक्षापि न प्रतीयते प्रत्यगात्मनः यस्य कस्यचिदपि सर्गे प्रकृत्यपेक्षास्ति प्रत्यगात्मनः जीवात्मनः सर्गे प्रकृत्यपेक्षा अस्ति अहं यत्किमपि स्रष्टुं प्रवृत्तो भवामि तर्हि मत्कृते प्रकृतेः अपेक्षा अस्ति सामग्री समुदयादिकं विना अहं स्रष्टुं न प्रभवामि स तु कामाच्च स्वयं बहु भवति अतश्च अयं प्रत्यगात्मनः अपेक्षया अन्यः प्रकृत्यपेक्षायाः अपि अभावात् जीवः अत्र आनन्दमयः उपपादितः इति वक्तुं न शक्यते अपि तु परमात्मैव प्रत्यगात्मनः अपेक्षया अन्यः एव परमात्मा अस्मिन्नस्य च तद्योगं शास्ति अस्मिन्नेव अस्य परब्रह्मतत्त्वस्यैव योगं सम्बन्धं शास्ति अनुशासनं करोति पश्यन्तु कः अयं परमपुरुषः रसो वै सः रसगह्येवायं लब्ध्वा आनन्दी भवति इति अस्मिन् आनन्दमये रसशब्दः उच्यते आनन्दमये आनन्दमयः आनन्दप्रचुरः आनन्दः आनन्दस्वरूपः आनन्दरसः रसः एव अयं रसम् एवं लब्ध्वा रसम् एव अयं लब्ध्वा अयं कः जीवः रसं लब्ध्वा रसस्वरूपम् आनन्दस्वरूपम् आनन्दघनं तं परमपुरुषं लब्ध्वा प्राप्य आनन्दी भवति यावता परमपुरुषस्य आनन्दस्वरूपस्य आनन्दघनस्य परमात्मनः दिव्यमङ्गलविग्रहविशिष्टस्य
अखिलहेयप्रत्यनीकस्य समस्तकल्याणगुणाकरस्य उपलब्धिः न भवति, प्राप्तिः न भवति, अनुभूतिः न भवति। तावत्पर्यन्तं एतस्य जीवस्य कृतेपि आनन्दो नास्ति। तत्प्राप्तिर्भवति चेत् एषः आनन्दी, आनन्दः अस्मिन् अस्ति इति आनन्दी खलु। तं लब्ध्वा आनन्दी भवति। अतः रसम् इति चेत् आनन्दमयं लब्ध्वा इत्यर्थः। आनन्दमये एव रसशब्दनिर्देशः। रसशब्दनिर्देशं कृत्वा तस्मिन् अस्य अयम् इत्येवं रूपेण शब्दः। रसगह्येवायं लब्ध्वा, अयं लब्ध्वा, अयं जीवः लब्ध्वा। जीवस्य कृते रसस्वरूपस्य आनन्दमयस्य आनन्दप्रचुरस्य परमात्मनः परमपुरुषस्य लाभादेव आनन्दयोगः। लाभात् स्पष्टमुपपादयन्ति भाष्यकाराः सरलैः शब्दैः। जीवस्य तल्लाभाद् आनन्दयोगः, तल्लाभादेव आनन्दः इति अनुशासनं करोति, उपदेशं करोति। इति शास्ति शास्त्रम्, उपनिषत्शास्त्रं। तत्प्रकरणे एव रसगह्येवायं लब्ध्वा आनन्दी भवति। प्रत्यगात्मनोऽपि यल्लाभात् आनन्दयोगः प्रत्यगात्मनः परमपुरुषप्राप्त्या एव आनन्दः। तत्प्राप्तिर्नास्ति चेत् आनन्दः नास्ति। यल्लाभाद् आनन्दयोगः सः तस्माद् अन्य एव खलु भवेत्। यस्य प्राप्त्या मत्कृते आनन्दो भवति सः मदपेक्षया भिन्नः एव। भिन्नस्यैव खलु योगः भवति, प्राप्तिः भवति, सम्बन्धः भवति। अतः सः आनन्दमयः मत्कृतेपि मयि अनुभूतिं पूर्णरूपेण अवाप्य अनुभूयमानः सः परमात्मा आनन्दमयः प्रत्यगात्मापेक्षया मदपेक्षया सर्वथा भिन्नः एव। अतः तत्र आनन्दमयशब्देन उच्यमानः प्रत्यगात्मा नैव च नैव, अपि तु आनन्दमयः परं ब्रह्मैव इति आनन्दमयाधिकरणम्। आनन्दमयोऽभ्यासात् विकारशब्दान्नेति चेन्न प्राचुर्यात् तद्धेतुव्यपदेशाच्च मान्त्रवर्णिकमेव च गीयते नेतरोऽनुपपत्तेः भेदव्यपदेशाच्च कामाच्च नानुमानापेक्षा अस्मिन्नस्य च तद्योगं शास्ति इति अष्टसूत्रात्मकम् इदम् आनन्दमयाधिकरणं सम्पूर्णम्। श्रीमते रामानुजाय नमः।
अग्रे अन्तस्तद्धर्मोपदेशादिति अन्तराधिकरणं तत् अग्रिमे वर्गे आलोकयामः।